प्रधानमन्त्रिणः दक्षिणाफ्रीकायात्रायाः अन्तिमं दिनमद्य ईरान्, मोजाम्बिया, इथियोपियां समेत्य अनेकेषां देशानां नेतृभिः समं समाचरिष्यति। द्विपक्षीयाः वार्ताः, महत्त्वपूर्णेषु प्रकरणेषु भविष्यति विचारः। दक्षिणाफ्रीकादेशस्य राष्ट्रपतिः रात्रि राजकीयं भोजम् आयोजितवान्। प्रधानमन्त्री मोदी अथ विश्वस्य प्रमुखाः नेतारः सम्मिलिताः अभवन्। ब्रिक्स नेतारः भारतस्य चन्द्रयानाभियानस्य सफलतामालक्ष्य प्रधानमन्त्रिणं वर्धापितवन्तः। तृतीय चन्द्रयानस्य चन्द्रतटे सफलतावतरणम् उद्दिश्य सततं प्राप्नुवन्ति शुभकामना सन्देशाः। अधिदेशं दृष्टिं गतम् उत्साहमयं वातावरणं। संयुक्तराज्य अमेरिका रूस सहिताः अनेके देशाः शुभकामनाः व्यक्तवन्तः। संयुक्तराष्ट्रमहासभया अपि कृता अनुशंसा। जयपुरे G20 व्यापार निवेश मन्त्रालयस्य मन्त्रणा अद्य प्रभृति प्रारभते। वाणिज्यमन्त्री पीयूष गोयलः करिष्यति अध्यक्षताम्। प्रधानमन्त्री मोदी प्रकाशयिष्यति दृश्य श्रव्य तन्त्रीयं सन्देशम्। भारतस्य G20 समूहस्य अध्यक्षतायाः अन्तर्गतं संस्कृति कार्यसमूहस्य चतुर्थम् उपवेशनं वाराणसी नगरे आयोज्यते। उपवेशनस्य उद्देश्यं नीतिनिर्धारणे संस्कृतेः महत्त्वं प्रकाशयन् कार्यशीलपरिणामस्य सम्प्रापणम् अस्ति। भारतस्य युवा चतुरंग क्रीडकः आर प्रज्ञानन्दः पुनरद्य खेलिष्यति प्रतियोगितायाः निर्णायकं द्वन्द्वम्। विश्वस्य शीर्षस्तरीयेण चतुरंग क्रीडकेण समं भविष्यति तदीया एषा स्पर्धा। प्रतियोगितायाः अन्तर्गतं क्रीडितम् अद्य चक्रद्वयं समानाङ्कत्वं प्राप्तवत्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी दक्षिणाफ्रीकादेशस्य यात्रायाम् अस्ति। प्रधानमन्त्री अद्य ब्रिक्स अफ्रीका आउटरीच इत्यत्र अथ च ब्रिक्स प्लस डायलॉग इति कार्यक्रमे सहभागं करिष्यति। एषः कार्यक्रमः ब्रिक्स शिखरसम्मेलनस्य गतिविधिरूपेण आयोजयिष्यते। एतदतिरिच्य प्रधानमन्त्री अनेकैः नेतृभिः सह द्विपक्षीयोपवेशनं करिष्यति। प्रधानमन्त्री मोदी जोहान्सबर्ग इत्यत्र 15 ब्रिक्स शिखरसम्मेलने सहभागं कृतवान्। अत्रावधौ प्रधानमन्त्री अनेकेषु प्रकरणेषु चर्चां कृतवान्। UNSC इत्यत्र परिष्काराय निश्चितसमयसीमायाः निर्धारणार्थम् आह्वानं कृतवान्। सहैव ब्रिक्स देशेषु परस्परं कौशलं गतिशीलतां च वर्धयितुं सबलम् उपस्थापितवान्। जोहान्सबर्ग स्थलस्य एकस्मिन् विश्रामगृहे एकत्रितः भारतीयः समुदायः प्रधानमन्त्रिणः नरेन्द्र मोदिनः अभिवादनं कृतवान्। अत्रान्तरे प्रधानमन्त्रिणः मोदिनः नामघोषः सञ्जातः। तत्रैव मोदिनः हस्ताक्षरम् अपि केचन स्वीकृतवन्तः। दक्षिणाफ्रीकादेशे प्रधानमन्त्रिणा समं मेलनार्थं जनेषु महान् उत्साहः दृष्टिं गतः। महिलाः, बालाः, समूहेषु उपस्थिताः च जनाः तत्र मोदिमेलनार्थं समागताः। तावत् प्रधानमन्त्रिणा कृतं समेषाम् अभिवादनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य रूस देशस्य विदेशमन्त्री सर्गेई लाव्रोव इत्येषः द्विपक्षीयान्ताराष्ट्रियप्रकरणेषु चर्चितवन्तौ। दक्षिणाफ्रीकादेशस्य जोहान्सबर्ग स्थले आयोज्यमानात् ब्रिक्स शिखरसम्मेलनात् पृथक् नेतृद्वयेन संयुक्तराष्ट्र G20 ब्रिक्स सन्निभेषु च व्यापकेषु द्विपक्षीयान्ताराष्ट्रियप्रकरणेषु विचारं साधितवन्तौ। डॉक्टर जयशंकरः सामाजिक सञ्जालपटले उक्तवान् यत् ब्रिक्स शिखरसम्मेलनावसरे रूस देशस्य विदेशमन्त्रिणा सर्गेई लाव्रोव इत्यनेन सह सम्मिल्य मोदम् अनुभवामि। लाव्रोव इत्यनेन समं सद्यः सञ्जातेषु वैश्विक घटनाक्रमेषु आवश्यकी चर्चा समाचरिता।
डॉक्टर जयशंकरः उक्तवान् यत् रूस देशस्य विदेशमन्त्री चन्द्रतले चन्द्रयानस्य सफलावतरणम् उद्दिश्य शुभकामनाः प्रदत्तवान्। तृतीय चन्द्रयानस्य सफलावतरणस्य अनन्तरं शुभकामनाः अनवरतं प्राप्यन्ते। राष्ट्रपतिम्, उपराष्ट्रपतिं, प्रधानमन्त्रिणं च समेत्य देशस्य अनेके गणमान्याः चन्द्रयानस्य सफलतायै शुभकामनाः प्रकटितवन्तः। तृतीय चन्द्रयानस्य चन्द्रमसि अवतरणानन्तरं राष्ट्रपतिना शुभकामना सन्देशे उक्तं यत् तृतीय चन्द्रयानस्य अवतरणं कञ्चन महत्त्वपूर्णः अवसरः अस्ति। तादृशी घटना अस्ति या हि जीवने प्रायः एकवारं भवति। एतेन उपलब्धिना भारतं गौरवान्वितम् अस्ति। उपराष्ट्रपतिः उक्तवान् यत् चन्द्रमसि भारतेन स्वीयं कीर्तिमानं स्थापितम्। प्रधानमन्त्री नरेन्द्र मोदी दक्षिणाफ्रीका देशस्य जोहान्सबर्ग इत्यतः दृश्यश्रव्यमाध्यमेन कार्यक्रमे सम्मिलितः अभवत्। चन्द्रयानस्य सफलावतरणे देशे उत्साहमयं वातावरणम् अस्ति। संयुक्तराज्य अमेरिकायाः उपराष्ट्रपतिपदासीना कमला हैरिस इत्येषा चन्द्रयान-3 इत्येतस्य दक्षिणध्रुवीयक्षेत्रे ऐतिहासिकम् अवतरणम् उद्दिश्य भारतं वर्धापितवती। कमला हैरिस इत्येषा उक्तवती यत् चन्द्राभियाने सम्मिलितेभ्यः समेभ्यः वैज्ञानिकेभ्यः अभियान्त्रिकेभ्यः च एषा अविश्वसनीया उपलब्धिः अस्ति। अभियाने अथ अन्तरिक्षान्वेषणे भारतेन सह सहभागितायां वयं गर्वम् अनुभवामः। तृतीय चन्द्रयानस्य सफलम् अवतरणम् अवलम्ब्य संयुक्तराष्ट्रमहासभायाः अध्यक्षस्य प्रवक्त्री पॉलिना कुबियाक इत्येषा भारताय शुभकामनावचांसि उक्तवती। It is something that we kind of shared this morning. I mean, the president congratulates India, obviously. It was within the OPGA office, many of the Indian colleagues were celebrating that achievement. G20 व्यापार निवेश मन्त्रालयस्य मन्त्रणा अद्य प्रभृति जयपुरे प्रारभते। एतस्मिन् महत्त्वपूर्णे उपवेशने प्रधानमन्त्रिणः दृश्यश्रव्यसन्देशः प्रकाशयिष्यते। उपवेशने भारतीय अध्यक्षतायाः अन्तर्गतं वैश्विक व्यापार निवेश सम्बद्धेषु प्रकरणेषु सहमत्यर्थं ध्यानं केन्द्रितं स्यात्। भारतस्य G20 समूहस्य अध्यक्षतायाः अन्तर्गतं संस्कृतिकार्यसमूहस्य चतुर्थम् उपवेशनं वाराणसीनगरे आयोज्यमानमस्ति। आधिकारिकतया उपवेशनस्य समारम्भः अद्य G20 देशानां सांस्कृतिककार्यसमूहेन समं भविष्यति। उपवेशने दिनद्वयस्य प्राथमिकविषयान् अवलम्ब्य चर्चा समाचरिष्यति, यस्य उद्देश्यं नीतिनिर्धारणे संस्कृतेः महत्त्वं प्रकाशयन् कार्यशीलपरिणामस्य सम्प्रापणम् अस्ति। उपवेशनस्य समापनं च अगस्तमासस्य 26 दिनाङ्के विधास्यते। उपवेशने G20 समूहस्य सदस्यदेशाः, आमन्त्रितदेशाः अथ विभिन्नान्ताराष्ट्रियसङ्घटनानां प्रतिनिधयः प्रतिभागितां समाचरन्ति। एतदतिरिच्य 9 आमन्त्रितदेशाः अपि सम्मेलने उपस्थिताः सन्ति। इत्थम् आहत्य प्रायः 70-100 प्रतिनिधयः वाराणसीस्थे सम्मेलने सहभागितां समाचरन्ति। क्रोएशिया देशस्य डुब्रोवनिक नगरम् अद्यत्वे गेम ऑफ थ्रोन्स इत्यस्य चलच्चित्रस्य दृश्याङ्कनाय विख्यातमस्ति। परं केचन एव एतत् तथ्यं जानन्तः स्युः यत् विगतेभ्यः 27 वर्षेभ्यः DICSEP अर्थात् पुराण संस्कृत महाकाव्याधृतस्य अन्ताराष्ट्रियसम्मेलनस्य आयोजनं डुब्रोवनिक नगरे भवति। त्रिवार्षिकम् एतत् सम्मेलनं विदुषः आकृष्टान् करोति। अनतिचिरम् एव सम्पन्ने त्रिवार्षिकसम्मेलनस्य 10 संस्करणे 15 देशेभ्यः चिताः 33 संख्याकाः पुराण रामायण महाभारताध्ययन क्षेत्रीयाः विद्वांसः शोधपत्र प्रस्तुतये तत्र आमन्त्रिताः आसन्।
डॉक्टर चन्द्रभूषण झाः तत्र आधुनिके संस्कृतसाहित्ये रामायणस्य रिक्तविषये स्वीयं शोधपत्रं प्रस्तुतवान्। पाश्चात्यविद्वांसः समकालीनसंस्कृतलेखनस्य परिधिं प्राचुर्यं च ज्ञात्वा विशेषरूपेण च रामायणाद्धृतानि तथ्यानि ज्ञात्वा आश्चर्यान्विताः अभवन्। तत्र सम्मेलने सहभागकर्तृषु विद्वत्सु प्रोफेसर रॉबर्ट गोल्डन मैन, प्रोफेसर मैक कॉमोस टेलर, प्रोफेसर रेनेट सह क्रेसिमिर इक्रेनिच इत्येतेन अन्यतमाः आसन्। एतस्य सम्मेलनस्य अग्रिमं संस्करणं तु 2026-2000 अगस्त मासे आयोजयिष्यते। भारतस्य युवचतुरङ्गक्रीडकस्य आर् प्रज्ञानन्दस्य अथ च विश्वस्य उत्कृष्टचतुरङ्गक्रीडकस्य मैग्नेस् कार्ल्सन् इत्यस्य च मिथः क्रीडितायाः फीडे विश्वचषकप्रतियोगितायाः अन्तिमचक्रीया द्वितीया स्पर्धा अपि समानाङ्कत्वम् अभजत। उभाभ्यां क्रीडकाभ्यां 30 क्रमान् यावत् प्रक्रीड्य समानाङ्कस्थितौ सहमतिः अभिव्यक्ता। अद्य बृहस्पतिवासरे निर्णायकस्पर्धायां भवेत् विश्वविजेतुः निर्णयः। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।